अर्जुन उवाच नमस्ते सिद्धसेनानि आर्ये मन्दरवासिनि कापाली कपिले कृष्णपिङ्गळे भद्रकाली नमस्तुभ्यं महाकाळीनमोऽस्तुते चण्डीचण्डे नमस्तुभ्यं तारिणीवरवर्णिनि महाभागे, कात्यायनिमहाभागे विजये जये सिखिपिञ्चिध्वजधरे नानाभरणभूषिते अट्टसूलप्रहरणे खड्गखेटकधारिणी गोपेन्द्रस्यानुजे ज्येष्ठे नन्दगोपकुलोद्भवे महिषास्पृक् प्रिये नित्यं पीतवासिनी अट्टहासे कोकमुखे नमस्ते स्तुरणप्रिये उमे शाकम्भरिश्वेते कृष्णे कैटभनासिनि विरूपाक्षि सुधूम्राक्षि नमोऽस्तुते ेदश्रुतिमहापुण्ये ब्रह्मण्ये जातवेदसि जम्बूकटकचैत्येषु नित्यं सन्निहितालये त्वं ब्रह्मविद्याविद्यानां महानिद्रा च देहिनां स्कन्दमातर्भगवति दुर्गे स्वाहाकारः स्वधा चैव कलाकाष्ठा सरस्वती सावित्री वेदमाता च तथा वेदान्त उच्यते स्तुतासि त्वं महादेवी विशुद्धेनान्तरात्मना जयो भवतु मे नित्यम् त्प्रसादाद्रणाजिरे कान्तारभयदुर्गेषु भक्तानां चालयेषु च नित्यं वससि पाताले युद्धे जयसि दानवान् त्वं जम्भनी मोहिनी च माया ह्रीं श्रीस्तदैव च प्रभवति चैव जननी तथा तुष्टिः पुष्टिभृतिर्दीप्ति चन्द्रादित्यविवर्धिनी भूतिर्भूतिमतां सङ्ख्ये वीक्षसे सिद्धचारणैः इति श्रीमन्महाभारते भीष्मपर्वणि त्रयोविंशोऽध्याये अर्जुनकृतिश्री दुर्गास्तोत्रं सम्पूर्णम्